विभूति ओमित्यज्ञहोत्रमनुजानाति ओमिति ब्राह्मण प्रवचन्नाः ब्रह्मोपाप्नवामीति ब्रह्मैवोक्त्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यक्पौरुषष्टिः स्वाध्याय प्रवचने देवेति नाको मौद्गल्यः तद्धितपस्तद्धितपः सङ्गिरेरिव ऊर्ध्वपवित्रो वादने वस्वमर्त्योऽन्ते वाधिनमनिधास्ति सत्यं वद धर्मं जराय प्रजातं त्वं माव्यमत्सेत्सीः सत्यान्न प्रमदधव्याध्याय प्रवचनाभ्यान्न प्रमदधव्यं देवपितृकार्याभ्यान्न प्रमदधव्या अतिथिदेवो भवितराणि यान्यस्माकं सुदरितानि तानि त्वयोपास्यानि नोजितराणि एके चावगुच्छ्रेयाकुं ब्राह्मणाधेजं अश्रद्धयाधेजं श्रयाधेजं हृयाधेजं भिजाधेजं संविदाधेजं अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता